श्री केतु षोडशनाम स्तोत्रम्। स्कन्द उवाच मृत्युः पुत्रसिखी केतुश्चालनोत्पातरूपधृक् बहुरूपश्च धूम्राभ श्वेता कृष्णश्च पीतभृत् छायारूपी ध्वजा पुच्छो जगत्प्रलयकृत् सदा अदृष्टरूपो दृष्ट्वेश्चेच्चन्तूनां भयकारकः नामान्येतानि केतोश्च नित्यं यः प्रयतः पठेत् केतुपीडार्तस्यास्ति सर्पचोराग्निभिर्भयम् दानं दद्यात् गृहज्ञाय वैडूर्यं केतवे तदा यः पठेत् प्रयतो नित्यं पक्षं पक्षार्धमेव वा मुक्तः सर्वभयेभ्योऽपि सर्वान् कामानवाप्नुयात् इति श्रीकेतु षोडशनाम स्तोत्रं सम्पूर्णम्।